महाशास्त्रे नमः महादेवाय नमः महादेवसुताय नमः अव्यया त्रिलोकरक्षकाय नमः ॐ धन्विने नमः ॐ तपस्विने नमः ॐ भूतसैनिकाय नमः ॐ मन्त्रवेदिने नमः ॐ महावे ॐ जगदीश्वराय नमः ॐ लोकात्यक्षाय नमः ॐ अद्रगण्याय नमः ॐ श्रीमते नमः ॐ अप्रमेय पराक्रमाय नमः ॐ सिंहरुराय नमः ॐ गजारु वीराय नमः ॐ मनाप्राणिनिषेविताय नमः ॐ भूतेशाय नमः ॐ भूतिताय नमः ॐ भृत्याय नमः ॐ भुजङ्गाभरणोज्वलाय नमः ॐ इक्षुधन्विने नमः ॐ पुष्पबाणाय नमः य नमः ॐ देवाय सुताय नमः ॐ विघ्नेशाय नमः ॐ वीरभद्रेशाय नमः ॐ भैरवाय नमः ॐ शमुप्रियाय नमः ॐ मेरुशृङ्गसुवासिनाय नमः ॐ मुनिसङ्घनिषेविताय नमः ॐ देवाय नमः ॐ भद्राय नमः ॐ जगन्नाथाय नमः ॐ गणनाथाय नमः ॐ गणेश्वराय नमः ॐ महायोगिने नमः ॐ महामायिने नमः ॐ महाज्ञानिने ॐ महास्तिराय नमः ॐ देवशास्त्रे नमः ॐ भीमःपराक्रमाय नमः ॐ नागहाराय नमः ॐ नागकेशाय नमः ॐ व्योमकेशाय नमः ॐ सनातनाय नमः ॐ सगुणाय नमः नित्यतृप्ताय नमः ॐ निराश्रयाय नमः ॐपाश्रयाय नमः ॐ गणाधीशाय नमः ॐ चतुच्छष्टिकलामयाय नमः ॐग्यजुसामाथर्वात्मने नमः ॐ मल्लतासुरभञ्जनाय नमः ॐ त्रिमूर्तये नमः ॐ ैत्यमथये नमः ॐ पुरुषोत्तदाय नमः ॐ कालज्ञानिने नमः ॐ महाज्ञानिने नमः ॐ कामदाय नमः उपविक्षाय नमः ॐ महावृक्षाय नमः ॐ विद्यावृक्षाय नमः ॐ विभूतिदाय नमः ॐ संसारतापविक्षेत्रे नमः पशुलोकभयङ्कराय नमः ॐ रोगहन्त्रे नमः गर्वविभञ्जनाय नमः सर्वशास्त्रार्थतत्त्वध्याय नमः ॐ नीतिमते नमः पापभञ्जनाय नमः ॐ पुष्कलापूर्णा भक्तानुकम्पिने देवेशाय नमः भगवते नमः भक्तवत्सवाय नमः इति श्री अय्यप्पा